భక్తి మార్గమే అగ్నిర్వజ్రభవ ఆదిత్యాయవత్తేజో భవ విష్ణుర్వ శ్రీమాన్ భవ బ్రహ్మాయురాయుర్భవ అశ్వరాయి 14 నామాల్లో గొప్ప శక్తివంతమైన నామం ప్రథమ సంవత్సరం మాకు సంపూర్ణ కృపాకరు దేవి సర్వకామార్థ సిద్ధయే ఉత్తమోత్తరధన్యాన్యం అశ్వత్థాయకి భవదో ప్రజానాం భవసి మాతా ఆయువంతం కరోతు మహాన మహాదే ఇచ్చేశారు. వారికి విజయదుర్గ అమ్మవారి ఆశీస్సులు వారి కుటుంబ సభ్యులపై వారిపై ఎల్లవేళలా అచ్యుత ప్రాహార్జిత ప్రేమేదాః దుర్గా చంద్రప్రజా వృత్తా మహేశ్వరా దుర్గా యమానక్షహార్తి విశ్రుతా సంపూర్ణ ధనం ధాన్యం పశుభో పుత్రలాభం శత సంవత్సరం దీర్ఘం దీర్ఘమాయుః. जय बोलो श्री दुर्गा माता की। ओम ध्रुवधेरा जवनो ध्रुवं देवो बृहस्पतिः सर्वं रक्षाच्च राष्ट्रं नमोस्तु लोकमातपुत्रमर्वदा दशागुणादि अग्निस्नेह आदित्यमदेवो श्रीमानः ब्रह्मराजः आदिराजः शिवग्रहां धर्मायुः नमः ओम मनीषायै नमः ओम विद्यावासिन्यै नमः ओम तेजोवत्यै नमः ओम महामात्रे नमः ओम कोटिसूर्य समप्रभायै नमः ओम देवतायै नमः ओम अग्निरूपायै नमः ओम सदौजसे नमः ओम वर्णरूपिण्यै नमः ओम गुणाश्रयायै नमः ओम गुणमायै नमः ओम गुणत्रयविवर्जितायै नमः ओम कर्मज्ञानप्रदायै नमः ओम कांतायै नमः ओम सर्वसम्मानकारिण्यै नमः ओम धर्मज्ञानायै नमः ओम धर्मनिष्ठायै नमः ओम सर्वकर्माविवर्जितायै नमः ओम कामाक्षयै नमः ओम कामसंहार्त्यै जीवावरधोषग्धमाणाइत्यपि निगमे भवति शतमिति शतं दीर्घमायुः शतमैश्वर्यं भवति शतमनन्तं भवति शतमेनामेव शतात्मानां शतमिति शतं दीर्घमायुः शतमानं भवति शतायत् पुरुषः महादेव महादेवराज दुर्गा देवता संपूर्ण कृपा करुणा कटाक्षमस्तु राजन नारायणी नमोस्ते महादेवे विद्महे सुपत्नीः धीमहि तन्नो लक्ष्मी प्रचोदयात्
कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो प्रचोदयात् बीजानत्रं विद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्राह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो महादेव्ये च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मीप्रचोदयात् दुर्गाम्बिके देवता सहिता इति दिव्यमङ्गलनीराजनं दर्शयामि नमस्कारान् करोमि उमकान्ताय कान्ताय कामिदाहार्थप्रदायिने श्रीगिरीशाय देवेशां मल्लिनाथाय मङ्गलं मङ्गलाशासनपरिवधाचार्य पुरोगवै सर्वैश्च पूर्वैराचार्यै सकृयायास्तु मङ्गलौ दिव्यमङ्गलनीराजनं दर्शयामि महादेवे च विद्महे विष्णुपत्नेः च धीमहि तन्नो लक्ष्मीप्रचोदयात् सम्पूर्णकृपा करुणा कटाक्षफलितमस्तु महादेवता सहिता सम्पूर्णाः कृतमस्तु सम्पूर्णकृपा करुणा कटाक्षफलितमस्तु नमः ओम सुजयाय नमः ओम जया भूमिष्ठाय नमः ओम जाह्नव्यै नमः ओम चिरपूजिताय नमः ओम शास्त्राय नमः ओम शास्त्रमायाय नमः ओम नित्याय नमः ओम शुभाय नमः ओम चंद्रार्तमस्तकाय नमः ओम भारत्यै नमः ओम ब्राह्मण्यै नमः ओम कल्पाय नमः ओम करायै नमः ओम कृष्णपिङ्गलाय नमः ओम ब्राह्म्यै नमः इंद्राय नमः ओम महामायाय नमः ओम जगत्सृष्टाधिकारिण्यै नमः ओम ब्रह्माण्डकोटिसंस्थानाय नमः ओम कामिन्यै नमः ओम कमलालयाय नमः ओम काञ्चायिन्यै नमः ओम कलातीताय नमः ओम कालसंहारकारिण्यै नमः ओम योगनिष्ठाय नमः ओम योगिगम्याय नमः ओम योगिध्येयाय नमः ओम तपस्विन्यै नमः ओम ज्ञानरूपाय नमः ओम निराकाराय नमः ओम भक्ताभीष्टफलप्रदाय नमः ओम भूतात्मिकाय नमः ओम भूतमात्रे नमः ओम भूतेशाय नमः ओम सदाहरिमत्यर्काय भवाय नमः ओम शुभ्राय नमः ओम सूक्ष्माय नमः ओम मात्राय नमः ओम निरालसाय नमः ओम निन्नदाय नमः ओम नीलसङ्काशाय नमः ओम नित्यानन्दाय नमः ओम हराय नमः ओम पराय नमः ओम सर्वज्ञानप्रदाय नमः ओम अनन्ताय नमः ओम सत्याय नमः ओम दुर्लभारूपिण्यै नमः ओम सरस्वत्यै नमः ओम सर्वगताय नमः ओम सर्वाभीष्टप्रदायिन्यै नमः ओम श्री दुर्गा देव्यै नमः। इति श्री दुर्गा देवी अष्टोत्तरशतनामावली समाप्तः। वेदान्तमङ्गलकर्पूरे नीराजनं दर्शयामि। ईश्वरीय अभिवृद्ध्यर्थं श्री दुर्गा माता परिपूर्ण कृपा करुणा कटाक्ष फल सिद्धिरस्तु तदास्तु अनुकोंడి